श्रीः श्रीमते रामानुजाय नमः श्रीमते निगमान्तमहादेशिकाय नमः श्रीरङ्गनाथदिव्यमणिपादुकाभ्यां नमः श्रीकवितार्किरसिंहस्य सर्वदन्त्रस्वदन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्या पत्तति द्वितीया श्रीरङ्गरामानुजमहादेशिकाय नमः श्रीमान् श्रीमान्वेङ्कटनाचार्यकवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदाकृति वन्दे विष्णुपदासक्तम् तं रुषिं दाञ्जपादुकां यदा ता षडजित्संज्ञा मच्चित्तविजयाद्योगो त्रमिडोपनिषन्निवेशसून्यान् अभिलक्ष्मीरमणाय रोषयिष्यन् ध्रुवमाविषदि स्म पादुगात्मा षडगो स्वयमेव मानदीयगा नियतं मणिपादुगे तदानगा स मुनिस्ते षडगो बिज्ञां त्वदुपाश्रितपादजादवं स प्रतिपत्यै परमादनरूपम् मुनि ना मनि पादुगी त्वया च प्रदीदा प्र्याम्षार्गो बसम् ययीव त्विदयम् जगलो बजीव्यमासीत् प्रतमीने श्रुद्धीरन्यदस्तद्धत्ता आकन्यकर कादासहस्रं झडको बसूरे मञ्जुप्रणादा मणिपदुके त्वां तदेकनामानमनुस्मरन्ती यः सन्दर्वव्यवदान तुङ्गां शेषत्वकाष्ठा मम जन्मुरारे त्वया सौ कृदो भूचडको बसूरिः चय्यात्मना मधुरिपोरसि शेषभूता पादाश्रयेण च पुनर्द्विगुणीकृतं तत् विभागव भगवदशेषदया तदेव व्यङ्तुम्बदामणि सडारि पदं पिबर्षि पत्येन देवी षडगो बमुनिस्तवासीत् तस्यापि नामवगनान्मणिपादुके त्वं शेषि बपुव युवरो युवयोरभिशेष सायी शेषं त्वशेषमभिशेषपदे स्थितं वघा विन्त्यस्तं वादविगतकदिर्विस् विश्वकाचान्दसिन्धो गो कुम्बीसूनो रसुरकबल प्राचीनस्वैरभाषा नित्यं जाता षडरिपुदनोर्निष्पदन्ति मुगा ते प्राचीनानां पादुके पूर्वकन्या सडकोप इति समाज्ञा तव रङ्गतुरीण पादुके युक्ता सुते सहस्रमेवं सुक्तिः स्वयमेव इन्मया भवति इति श्रीकवितार्किकसिंहस्य सर्वदन्त्रस्वदन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे समाख्या वधति द्वितीया कवितार्किक सिंहाय कल्याणगुणशालिनी श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः अणीन् रामानुजदासन् लोका समस्ता सुखिनो भवन्तु सर्वे जना सुखिनो भवन्तु